നമസ്കാരः. അഹമദ്യ ഭർതൃഹരേः വാക്യപദീയം നാമ ഗ്രന്ഥस्य സാമാന്യപരിചയः कर्तुम् उद्दिश्यते. प्रमुखः वैयाकरणदार्शनिकः भवति भर्तृहरिः. व्याकरणदर्शनप्रतिपादकेषु वैयाकरणेषु अयं भर्तृहरिः प्रथमगणनीयः भवति. पदवाक्यप्रमाणज्ञः इत्युपाधिद्वारा पण्डिताः तं व्यवहरन्ति. पदवाक्यप्रमाणज्ञः एवमेव महावैयाकरणः इत्यपि च पण्डिताः तं व्यवहरन्ति. महावैयाकरणः अयं भर्तृहरिः वेदानाम् अध्ययनं कृत्वा तेषु अपि अगाधं ज्ञानं प्राप्तवान्. अत एव जैनवैयाकरणः वर्तमानसूरिः तं वेदविदाम् अलङ्कारभूतः इति निर्दिशति. वेदविदाम् इति निर्दिशति. अनन्तरं भर्तृहरेः देशविषये चिन्तयामः. भर्तृहरिः स्वस्य देशविषये किमपि न वदति. बलदेव उपाध्यायो नाम आचार्यः वैयाकरणः भवति, प्रसिद्धपण्डितः भवति बलदेव उपाध्यायः. बलदेव उपाध्यायो नाम आचार्यः भर्तृहरिः काश्मीरनिवासी भवति इति अभिप्रैति. वामनजयादित्यो, अभिनवगुप्तः, कल्हणः, हेलाराजः, पुण्यराजः इत्यादिभिः काश्मीरनिवासिभिः एव भर्तृहरिः अधिकतया समादृतः इत्यतः बलदेव उपाध्यायः अयम् अभिप्रायं प्रकटीकृतवान्. किन्तु अस्य अभिप्रायस्य प्रामाणिकता अस्ति इति वक्तुं न शक्नुमः. यतः भर्तृहरिः स्ववाक्यपदीयद्वारा भारते सर्वत्र प्रसिद्धिं प्राप्तवान्. यथा अन्यदेशवासिभिः भर्तृहरिः आदृतः तथैव काश्मीरनिवासिभिः इत्येव वक्तुम् उचितम्. अतः भर्तृहरेः देशविषये किमपि स्पष्टं प्रमाणं नास्ति इति वक्तुं शक्नुमः. एवमेव भर्तृहरेः कालविषये अपि स्पष्टं प्रमाणं नास्ति. स्वस्य ग्रन्थेषु भर्तृहरिः स्वस्य कालविषये किमपि न वदति. भर्तृहरिः पतञ्जलेः महाभाष्यस्य दीपिका नाम व्याख्यानं विरचितवान्. महाभाष्यदीपिका प्रसिद्धं भवति. महाभाष्यकारस्य पतञ्जलेः कालः क्रिस्तोः पूर्वं द्वितीयशतकस्य समीपे इति पण्डितानाम् अभिप्रायः. अतः तस्मात् परमेव भर्तृहरेः कालः. महाभाष्यस्य दीपिका नाम व्याख्यानं भर्तृहरिणा विरचितम्. अतः महाभाष्यकारस्य कालात् परमेव भर्तृहरेः कालः इति स्पष्टमेव. एवमेव वामनजयादित्यो 50-षट्शतवर्षस्य समीपे, क्रिस्तोः पश्चात् 50-षट्शतवर्षस्य समीपे काशिकायाः रचनां कृतवन्तौ. काशिकायां शब्दार्थसम्बन्धीयं प्रकरणं वाक्यपदीयम् इति उक्तं वर्तते. शब्दार्थसम्बन्धीयं प्रकरणं वाक्यपदीयम्. एतस्मात् काशिकायाः रचनात् पूर्वमेव वाक्यपदीयस्य रचनाकालः इति स्पष्टं भवति. वाक्यपदीम् अधिकृत्य काशिकायाम् उक्तं वर्तते. यस्मात् काशिकायाः रचनात् पूर्वमेव वाक्यपदीयस्य रचनाकालः इति स्पष्टमेव. आधुनिकपण्डितः जॉर्ज कार्डोने महाशयः आङ्ग्लेयपण्डितः भवति. संस्कृतव्याकरणे तस्य अगाधं ज्ञानमस्ति. तस्य प्रसिद्धग्रन्थः भवति पाणिनि ए सर्वे ऑफ रिसर्च. अस्मिन् ग्रन्थे जॉर्ज कार्डोने महाशयः एवम् अभिप्रैति यत् भर्तृहरेः कालः क्रिस्तोः पश्चात् 5मशतकात् पूर्वमेव भवितुमर्हति इति. क्रिस्तोः पश्चात् 5मशतकात् पूर्वमेव भर्तृहरेः कालः इति अभिप्रैति. एवम् उपयुक्तैः प्रमाणैः वयं ज्ञातुं शक्नुमः यत् भर्तृहरिः क्रिस्तोः पश्चात् 4th-5मशतयोः समीपे एव जीवितवान् इति ज्ञातुं शक्नुमः. अनन्तरं भर्तृहरेः प्रमुखग्रन्थः भवति वाक्यपदीयं. वाक्यपदीयमिति चिन्तयामः. वाक्यं च पदं च वाक्यपदे तदधिकृत्य कृतो ग्रन्थः वाक्यपदीयम् इति वाक्यपदीयशब्दस्य व्युत्पत्तिः. वाक्यं च पदं च वाक्यपदे तदधिकृत्य कृतो ग्रन्थः वाक्यपदीयम् इति. पतञ्जलेः महाभाष्य अनन्तरं स्थानं सर्वे आचार्याः वाक्यपदीयस्य कल्पयन्ति. पतञ्जलेः महाभाष्य अनन्तरं स्थानं द्वितीयं स्थानं वाक्यपदीयस्य भवति. कौण्डभट्टः, नागेशभट्टः इत्यादिभिः पश्चात्कालिकाः सर्वे आचार्याः स्वस्वसिद्धान्तानां प्रामाणिकतां स्थापयितुं तत्र वाक्यपदीयकारिकाः समुद्धरन्ति. स्वसिद्धान्तानां प्रामाणिकता स्थापयितुं वाक्यपदीयकारिकाः समुद्धरन्ति.
अनन्तरं वाक्यपदीय स्वरूपम् अधिकृत्य चिन्तयामः. वाक्यपदीये काण्डत्रयं वर्तते. ब्रह्मकाण्डं, वाक्यकाण्डं, पदकाण्डं च. ब्रह्मकाण्डं, वाक्यकाण्डं, पदकाण्डं च. तत्र प्रथमकाण्डं भवति ब्रह्मकाण्डं. ब्रह्मकाण्डस्य आगमकाण्डम् इति संज्ञान्तरमपि अस्ति, नामान्तरमपि अस्ति. आगमकाण्डम्. अत्र ब्रह्मकाण्डम् इति संज्ञा अन्वर्थः भवति. तद्यथा वेदान्तिभिः जगदुपादानभूतम् इति गृहीतं ब्रह्म वैयाकरणैः शब्दब्रह्मेति गीयते. तत् प्रतिपादनेन साकं ब्रह्मकाण्डे व्याकरणाध्ययनस्य प्रयोजनानि, व्याकरणस्य प्राधान्यम्, अपभ्रंशः, स्फोटः, ध्वनिः इत्यादि बहवः विषयाः ब्रह्मकाण्डे वर्तन्ते. द्वितीयकाण्डस्य नाम भवति वाक्यकाण्डम्. अत्र वाक्यकाण्डे वाक्यस्य अष्टलक्षणेन साकं वाक्योपयुक्तानां व्याकरणसिद्धान्तानां प्रतिपादनं वर्तते. वाक्यस्य अष्टलक्षणानि सन्ति. अत्र वाक्यकाण्डस्य प्रथमम् एवं वदति. आख्यातशब्दसङ्घातो जातिसङ्घातवर्तने इत्यादि रूपेण वाक्यस्य अष्टलक्षणानि वर्तन्ते. तत् प्रतिपादने साकं वाक्योपयुक्तानां व्याकरणसिद्धान्तानां प्रतिपादनं वाक्यकाण्डे वर्तते. तृतीयकाण्डस्य नाम भवति पदकाण्डं. पदकाण्डस्य प्रकीर्णकाण्डम् इति नामान्तरमपि अस्ति. पदकाण्डस्य प्रकीर्णकाण्डं नामान्तरमपि अस्ति. अत्र पदकाण्डे समुद्देशनामकेषु विभागेषु केषाञ्चित् तत्त्वानां व्याकरणसिद्धान्तानां प्रतिपादनमस्ति. समुद्देशनामकेषु विभागेषु चतुर्दशसमुद्देशाः पदकाण्डे वर्तन्ते. चतुर्दशसमुद्देशाः सन्ति पदकाण्डे. ते च जातिसमुद्देशः, द्रव्यसमुद्देशः, सम्बन्धसमुद्देशः, भूयोद्रव्यसमुद्देशः, गुणसमुद्देशः, दिक्समुद्देशः, साधनसमुद्देशः, क्रियासमुद्देशः, कालसमुद्देशः, पुरुषसमुद्देशः,